रामरक्षां पठेत् प्राज्ञः चतुर्थः श्लोकः अस्ति। रामरक्षां पठेत् प्राज्ञः पापघ्नीं सर्वकामदां शिरो मे राघवः पातु बालं दशरथात्मजः कौसल्येयो दृशौ पातु विश्वामित्रप्रियः श्रुती घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं जामदग्निजित् मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशः कटि अथवा कटिं पातु सखिनी हनुमत्प्रभुः ऊरु रघुत्तमः पातु रक्षकुलविनाशकृत् जानुनी सेतुकृत् पातु जङ्घे दशमुखान्तकः पादौ विभीषणश्रीदः पातु रामो अखिलं वपुः। एषः नवमः श्लोकः। एतावत्पर्यन्तं अत्र सर्वे देहभागान् रामः पातु इति प्रार्थना अस्ति। शिरः तस्मादारभ्य पादपर्यन्तं पादौ विभीषणशिरः पातु अनन्तरम् अन्ते अखिलं वपुः सर्वं देहं रामः पातु रक्षणं करोतु इति तत्र अन्तिमस्तुतिः प्रार्थना। तदनन्तरम् एतां रामबलोपेतां रक्षां यः सुकृती पठेत् यः पुण्यवान् अस्ति सुकृति सुप्रभातं यः सुकृति यः सुकृति इत्युक्ते यः शुभकार्यं करोति पुण्यकार्यं करोति सः पठति एता मामबलोपेतानुक्तम् एतत् स्तुतिं स्तोत्रं रामबलेन युक्तं स्तोत्रं यः पठति सः चिरायुः सुखी भवति पुत्रपौत्रेण युक्तः भवति सः विजयी अपि भवति विनयी अपि भवति। अत्र विजयी विनयी एतौ शब्दौ अस्ति विजयिन् विनयिन् इति प्रातिपदिकं तयोः प्रातिपदिकं प्रातिपदिकरूपं विजयी इत्यस्य प्रातिपदिकं रूपं विजयिन् विनयी शब्दस्य प्रातिपदिकं विनयिन् विजयी विनयी भवेत्। तदनन्तरम् अद्य एकादशश्लोकः। पातालभूतलव्योमचारणश्छद्मचारणः न द्रष्टुम् अपि शक्तास्ते रक्षितं रामनामभिः। अस्य पदच्छेदः पातालभूतलव्योमचारणः इति एकं पदं। तदनन्तरं छद्मचारणः अन्यं पदं। न द्रष्टुम् अपि शक्ताः ते रक्षितं रामनामभिः। अत्र क्रियापदम् अस्ति वा अस्मिन् श्लोके? रक्षितं वा क्रियापदम् अत्र नास्ति। विशेषणानि एव पातालभूतलव्योमचारिणः इत्युक्ते किं पाताल पाताललोकः पाताललोकः तदनन्तरं भूतल यो सञ्चरति ते ते जनाः अपि द्रष्टुम् अपि न शक्यते सत्यं कोऽपि जनः भवतु यदि वा केचरः अथवा भूवासिनः अथवा पातालवासिनः कोऽपि केऽपि भवन्तु कोऽपि
हाँ कोऽपि भवन्तु ते चारिणः सर्वे यत्र व्योम इत्युक्ते आकाशः व्योमः व्योमः आकाशः भूतलः भूमिः पातालः इत्युक्ते पाताललोकः तस्मिन् चारिणः एतेषु लोकेषु चारण ये चरन्ति ते तदनन्तरं छद्मचारिणः छद्मवेषेण चारिणः छद्म नाम कपटवेषेण कपटवेषेण अथवा ये जनाः चाठ्यं कुर्वन्ति शठवेषधारिणः सर्वे अवगच्छन्ति वा छद्म इत्युक्ते किं कपट गुप्त अथवा कपट नागेश महोदय कपटवेषः निजवेषः नास्ति तेषाम् अन्यवेषं स्वीकृत्य यद् कपटं कुर्वन्ति ते छद्मचारिणः ते जनाः अपि न द्रष्टुं शक्ताः ते शब्दः तु अस्ति तत्र ते इति पदम् एते जनाः रामनामेन रामनामभिः इति बहुवचनं प्रयुक्तमस्ति अत्र रामनाम्ना राम नामानि बहवः सन्ति तैः रक्षितं तैः रक्षितं न द्रष्टुं शक्ताः तैः रक्षितं पुरुषं तैः रक्षितं मानवं तैः रक्षितं भक्तं यदि यः रामभक्तः अस्ति तं रक्षितम् इति द्वितीया विभक्तिः रक्षितं रामनाम्ना रक्षितं पुरुषम् अथवा मानवम् कुजनाः सन्ति न द्रष्टुं शक्यते तैः न द्रष्टुं शक्यते ते जनाः एतद्विधं पुरुषं यः नाम रामनामभिः रक्षितं तं द्रष्टुं न शक्ताः न साध्यम् इति कोऽपि प्रश्नः अस्ति वा अग्रे गच्छामः भगिनी पठति वा रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यतेर्पापैर्भुक्तिर्मुक्तिञ्च विन्दति राम पदच्छेद इति राम इति रामभद्र इति रामचन्द्रः इति वा यो स्मरेत् वा स्मरेत् नरो न लिप्यते नरः पापैर्भुक्तिर्मुक्तिञ्च विन्दति पदच्छेदनं राम इति रामचन्द्रः इति वा स्मरन् नरः न लिप्यते पापैः मुक्तिः मुक्तिं भक्तिर्मुक्तिं च विन्दति अत्र भक्तिम् अथवा प्रायः पाठान्तरः अस्ति भुक्तिम् इति पापैः नरः न लिप्यते पापैः भुक्तिं मुक्तिं च विन्दति अस्य अर्थः कः राम इति सम्बोधनम् अपि भवितुमर्हति राम इति हे राम इति
रामभद्र इति हे रामभद्र इति रामचंद्र इति नाना नामानि सन्ति रामचंद्रस्य एतानि नामानि स्मरन् यः अस्ति स्मरन् इति शब्दस्य रूपं किं स्मरन् कुर्वन्नेव गच्छन् कुर्वन् स्मरन् इति स्मरन् इति शत्रन्तपदं शत्रुप्रत्ययः शत्रुप्रत्ययान्तः पदम् एतत् वयं दृष्टवन्तः पूर्वे अपि स्मरन् इत्युक्ते वर्तमानकालार्थे एव उपयुज्यते कण्टिन्यूस् कण्टिन्यूस् अथवा एट् द सेम् टैम् स्मरन् विशेषणम् एतत्तु वस्तुतः विशेषणमस्ति यः नरः अस्ति नरः इति कर्तृपदं नरः स्मरन् यः स्मरन् नरः अस्ति यः स्मरणं कुर्वन् अस्ति सः नरः न पापैः लिप्यते पापैः न लिप्यते पापस्य लेपनं न भवति परन्तु अपि च पापैः न लिप्यते तत् सत्यमेव अपि च किं भवति सः भुक्तिं मुक्तिं च विन्दति विन्दति प्राप्नोति विन्दति शब्दस्य अर्थः विन्दति अत्र अस्ति क्रियापदं लिप्यते अपि क्रियापदमेव लिप्यति कर्मणि प्रयोगे नरः पापैः न लिप्यते तस्य लेपनं न भवति परन्तु सः भुक्तिं मुक्तिं च विन्दति विन्दति प्राप्नोति किं प्राप्नोति भुक्तिं मुक्तिम् इत्युक्ते ऐश्वर्यं तदनन्तरं मुक्तिं मोक्षं प्राप्नोति एकनिमिषः अग्रे नागेश महोदय कृपया पठताम् अग्रे त्रयोदशश्लोकः जगज्जेत्र जगज्जत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेत् तस्य करस्थाः सर्वसिद्धयः तथापि पदच्छेदः दत्तः मया जगज्जेत्रा एकमन्त्रेण रामनाम्ना अभिरक्षितं यः कण्ठे धारयेत् तस्य करस्थाः सर्वसिद्धयः अत्र क्रियापदं धारयेत् अस्ति करस्थाः सर्वसिद्धयः भवन्ति भवन्ति इति क्रियापदं अत्र अध्याहारं करणीयं यः कण्ठे धारयेत् तस्य करस्थः सर्वसिद्धः जगज्जेत्रा इत्युक्ते जगज्जेत्रा एकमन्त्रेण रामनाम्ना इदानीं त्रीणि पदानि विभक्तिः का अत्र एकमन्त्रेण पदस्य विभक्तिः का प्रथमा विभक्ति न मन्त्रम् इति
शब्दः मन्त्रं फलं मन्त्रेण यथा रामेण तृतीया भवति तथैव एकमन्त्रेण जगज्जेत्रा जगज्जेतृ इति शब्दः तृ ऋकारान्त जगज्जेतृ जगतः जेतृ जगतः जेतृ जगत् जयति यः सः जगतः जेतृ जगज्जेतृ यथा पितृशब्दः अस्ति पिता पित्रौ पितरः जगज्जेत्रा इति चिन्तयन्तु जगज्जेत्र इत्यस्य पदस्य विभक्तिः का यथा पितृशब्दः अस्ति तथैव तृतीया एव पित्रा जगज्जेत्रा यत्रापि तृच् प्रत्ययः तृच् यथा नेतृशब्दः अस्ति नेता नेता शब्दः एव तृच् प्रत्ययान्तशब्दः जेत्रा यः जगतः जेता अस्ति सः जगज्जेतृ तेन जगज्जेत्रा अत्र जगज्जेता कः अथवा जगज्जेता कः अत्र ये रामनामं पठन्ति अथवा रामनाम एव रामनाम एव जगज्जेता जगज्जेता मन्त्रमेव जगज्जेता एकमन्त्रेण एक एव मन्त्रम् एकमेव मन्त्रमस्ति यः जगज्जेता रामनाम्ना रामनाम्ना अपि तृतीया विभक्तिः रामनाम्ना रामनाम इति मन्त्रं तेन अभिरक्षितम् तेन यः अभिरक्षितः रक्षितः अभिरक्षितं तं यः कण्ठे यः यः नरः यः पुरुषः अथवा नारी अपि कण्ठे धारयेत् तस्य धारयेत् इत्युक्ते धारणं करोति धारयेत् क्रियापदरूपं कस्मिन् लकारे अस्ति विधिलिङ्गलकारे यथा भवेत् गच्छेत् तथैव धारयेत् यः यः धारणं करोति तस्य करस्थाः सर्वसिद्धयः तस्य किं भवति सर्वसिद्धयः सर्वाः सर्वे सिद्धयः करस्थाः भवन्ति करस्था इत्युक्ते अतिसुलभाः भवन्ति सर्वे सिद्धयः अमरकोशे हस्ते भवन्ति सुलभाः भवन्ति सिद्धः कीदृशः सिद्धयः सर्वसिद्धः कीदृशः सिद्धः सिद्धयः इत्युक्ते उदाहरणं किम् अणिमा गरिमा तावद् शक्तिः अमरकोशे दत्तम् अणिमा गरिमा चैव लघिमा किमपि अष्टसिद्धयः सन्ति तत्र लघुत्वं प्राप्तुं शक्यते अदृश्यं तावत् अदृश्यम् अणिमा गरिमा गरिमा इत्युक्ते बहु बृहत् गात्रं प्राप्नोति अनुमानिव अणिमा अणिमा इति लघुत्वं भारत्वं गुरुत्वम् अष्टसिद्धयः सन्ति तत्र ते सिद्धयः अथवा ताः सिद्धयः अथवा आ,
अथवा सर्वं प्राप्नोति इति सर्वं सिद्धिं भवति सर्वकार्यं सिद्धि सिद्धि भवति अग्रे भगिनी सुजाता भगिनी वज्रपञ्जरनामेधं यो रामवचं वन् रामवचं स्मरेत् अह्याहताग्नः सर्वत्र लभते जयमङ्गलम् वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् वज्रपञ्जरनाम इदम् इति पदच्छेदः वज्रपञ्जरनाम इदं यः रामकवचं स्मरेत् अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम् क्रियापदानि सन्ति अत्र स्मरेत् तथा लभते प्रथमचरणे वज्रपञ्जरनाम इदं यः रामकवचं स्मरेत् यः रामकवचं स्मरेत् रामकवचमिति राममन्त्रं कवचमिति आवरणम् आवरणसदृशमस्ति रक्षणं करोति तत् रामकवचं यः स्मरेत् स्मरेत् अपि लिङ्गकारे एव विधिलिङ्गकारे स्मरेत् स्मरेत् मीन्स् लिङ्लकारे लिङ्लकारः कस्मिन् अर्थे प्रयुज्यते यत् विधि अर्थे अपि अस्ति विधिलिङ् विधि आज्ञा इत्यादि विधि विधायकं परन्तु अन्यस्मिन् अर्थे अपि प्रयुज्यते स्मरेत् लोट् न विधिलिङ्ग् एव विधिलिङ्ग् विधिलिङ्ग् लकार भवेत् इति विधि इति अर्थेपि प्रयुज्यते परन्तु प्रोबेबिलिटि इति अर्थेपि प्रयुज्यते स्मरेत् आशा प्रोबेबिलिटि इति स्मरेत् हू मैट् आर् हू रिसैट्स् हू मैट् रिसैट् दिस् रामकवचम् इन् दट् सेन्स् रामकवचं स्मरेत् सः वेन् वि से बालकः गच्छेत् इफ् यु जस्ट् से इट् केन् मीन् टु थिङ्ग्स् गच्छेत् मीन्स् शुड् गो बालकः गच्छेत् बालकः शुड् गो बट् बालकः यदि गच्छेत् तदा फलं प्राप्नुयात् बोथ् आर् लिङ्गकार in that sense what it means balaka yadi gachati if balaka goes that is a possibility yadi vrishtihi bhavet if vrishti happens rain happens in that sense also vidiling lakara is used it is not always should in that sense but also possibility probability so rama kavacham smaret yaha rama kavacham yo yaha has become yo yo because of visarga sandhi yaha rama kavacham smaret yaha purushah va manavah rama kavacham smarati idrisham rama kavacham smarati vajra panjara nama idam kavacham vajra panjara nama idattu vajra panjara vajra panjara iti avaranam vajra sadrusha panjara asti वज्रपञ्जरान् अति कठिनं छेत्तुं न शक्यं तादृशं रामकवचं स्मरति वज्र इत्युक्ते अति कठिनं वदतु अव्याहताज्ञः न छेदनं कर्तुं शक्यते
तत्तु वज्रपञ्जर नाम कोऽपि न अव्याहतं कर्तुं न शक्यते. अत्र वस्तुतः अव्याहताज्ञ नाम अव्याहतज्ञ ज्ञानी अव्याहत तस्य ज्ञानं ज्ञाने क्षतिः नास्ति इति. तस्य अर्थः कः? मिथ्यार्थज्ञानं नास्ति इति. मिथ्यार्थज्ञानं नास्ति. समीचीनज्ञानं भवति इति. अव्याहताज्ञः अव्याहतचक्रमपि अस्ति खलु, विधि विशुद्धिचक्रम् अव्याहतचक्रं चक्रे शरीरे अव्याहतम् अव्याहतं ज्ञानं न अस्ति. अव्याहताज्ञः स भवति. अव्याहताज्ञः तस्य अज्ञानं न भवति, मिथ्याज्ञानं न भवति. सर्वत्र लभते जयमङ्गलं, सर्वत्र जयमङ्गलं लभते, सर्वत्र विजयं लभते. सर्वत्र सर्वदा विजयं प्राप्नोति, लभते इति प्राप्नोति. लभते इति कीदृशं पदं, क्रियापदं? लट्लकाले, लट्लके वर्तमानकाल एव. आत्मने पदिधातुः अस्ति लभधातुः, लभते. प्रथमपुरुषे एकवचने लभते इत्युक्ते प्राप्नोति. अनन्तरं पञ्चदशश्लोकः. सूर्यकुमारी भगिनी नास्ति वा? अस्तु, अग्रे. गिरिजा. गिरिजा भगिनी. आदिष्टवान् यथा स्वप्ने राम रक्षाम् इमां हरः, तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः. सुलभ एव श्लोकः. आदिष्टवान् यथा स्वप्ने राम रक्षाम् इमां हरः इति वस्तुतः क्रियापदं नास्ति, परन्तु लिखितवान् इति क्रियासूचकमस्ति, क्रियासूचकं पदं लिखितवान्. आदिष्टवान् अपि यथा स्वप्ने आदिष्टवान् भूतकाले. भूतकाल कः आदिष्टवान्? स्वप्ने हरः आदिष्टवान्. हरः, हरः कः? शङ्करः. हरः स्वप्ने रामरक्षाम् इमाम् आदिष्टवान्. कम् आदिष्टवान्? बुधकौशिकऋषिम् आदिष्टवान्. आदिष्टवान् इत्युक्ते आदेशं दत्तवान् स्वप्ने. यदा स्वपिति, यदा शयने आसीत् निद्रायां, निद्रावस्थां यदा बुधकौशिकऋषिः आसीत्. बुधकौशिकऋषिः कः? अस्य मन्त्रस्य लेखकः, रचयिता. बुधकौशिकऋषिः यदा निद्रावस्थाम् आसीत् तदा स्वप्ने आगत्य हरः शङ्करः इमां रामरक्षाम् इमां रामरक्षाम्, रामरक्षा इति मन्त्रं, मन्त्रस्य नाम. इमाम् इति स्त्रीलिङ्ग द्विवचनशब्दरूपम्, इदं शब्दस्य. इमां रामरक्षाम्, रामरक्षामन्त्रं स्वप्ने निद्रावस्थां हरः शङ्करः भूत्वा आदिष्टवान्, आदेशं कृतवान्. यथा आदेशं कृतवान् तथा एव प्रबुद्धः बुधकौशिकः उत्थाय, निद्रायाः उत्थाय, निद्रायामासीत् तदनन्तरम् उत्थाय
बुधकोशकृषिः प्रातः उत्थाय तथैव यथा स्वप्ने आदिष्टवान् तथैव लिखितवान् तथा तस्य लेखनं कृतवान्. One more time, Mahadaya. Rama Rakshami Mam. Can you explain one more time the meaning of it? Etad Rama Raksha Stotram. Araha Kidrusha Uktan Swapne Tavat Ratak Kale Budhukoshka Ruti Uttitava Likitavan. बुधकोशकृषि इति इत्यस्य एतस्य मन्त्रस्य लेखकः तत्तु सर्वं तत्तु सर्वे जानन्ति एव इति मन्ये. नागेशमहोदय, बुधकोशकृषि तु लेखकः, सः किं कृतवान्? सः शयनं कृतवान्. यथा निद्रायाम् आसीत् तथा यदा निद्रायाम् आसीत् तदा स्वप्ने शङ्करभगवान् आगत्य तत् उपदेशं कृतवान्. आदिष्टवान् आदेशं तत् उपदेशं कृतवान्. एतत् पूर्णं मन्त्रं पूर्णं स्तोत्रम् आदेशं कृतवान्. तथा तदनन्तरं प्रातःकाले उत्थाय, प्रबुद्ध इत्युक्ते उत्थाय निद्रां कृतवान् किल, निद्रां कृतवान्. तदनन्तरं प्रातःसमये उत्थाय अरः किमपि आदिष्टवान्, तं सर्वं लिखितवान् इति. अवगच्छति वा नागेशमहोदय? प्रश्नः अस्ति? अग्रे वदति चेत् भवानेव वदतु. षोडशश्लोकः वदति वा नागेशमहोदय? आरामः आरामः कल्पवृक्षाणां, विरामः सकलापदाम्, अभिरामस्त्रिलोकानां, रामः श्रीमान् सनः प्रभुः. प्रभु आरामः कल्पवृक्षाणां. पदच्छेदः तु सुलभमेव. आरामः कल्पवृक्षाणां, विरामः सकलापदाम् अभिरामस्त्रिलोकानां, तत्र सन्धिः अस्ति. अभिरामः त्रिलोकानां विसर्गसन्धिः, अभिरामस्त्रिलोकानां. तदनन्तरं रामः श्रीमान् सः नः प्रभुः इति. रामस्य गुणवर्णनम् अस्ति. रामः कीदृशः? रामः कल्पवृक्षाणाम् आरामः. आरामशब्दस्य अर्थः आरामम् इत्युक्ते उद्यानवनम् अस्ति खलु? उपवनं. कल्पवृक्षाणाम् आरामः, यत्र कल्पवृक्षाः बहवः सन्ति. कल्पवृक्षाणां कल्पवृक्षाणां कल्पवृक्षः प्रसिद्धः किमर्थमस्ति? हरिचन्दनम् एतानि कल्पवृक्षाणि खलु? अहं न जानामि. कल्पवृक्षः इत्युक्ते देववृक्षः, यथा इन्द्रस्य उद्याने भवति कल्पतरुः. यथेष्टं वरं ददाति.
कामपि इच्छा कापि इच्छा भवेत् ताम् इच्छां ददाति कल्पवृक्षः मनसि किमपि भवेत् तं ददाति कल्पवृक्षः कल्पवृक्षाणाम् आरामः कल्पवृक्षाणाम् उद्यानवनं वनम् अत्र बहवः कल्पवृक्षाः सन्ति तथा रामः अस्ति इत्युक्ते किं रामः सर्वं ददाति सर्वाम् इच्छां पूरयति कल्पवृक्ष इति रामस्य विशेषणमस्ति अत्र तत्र एककल्पवृक्ष एव पर्याप्तम् एककल्पवृक्ष एव पर्याप्तं सर्वं सर्वान् सर्वाः इच्छाः दातुं परन्तु रामः तु कल्पवृक्षाणाम् आरामः एव वनमेव तदनन्तरं विरामः सकलापदां विराम इत्युक्ते विरामं भवति आपदां आपदानि निष्कासयति सकलाम् आपदां निष्कासयति आपदाम् इति कीदृशं शब्दं रूपम् इति द्रष्टव्यमस्ति किं भवति आपत् शब्दः आपत् सकारान्त दकारान्त दकारान्त आपत् आपद् दकार स्त्रीलिङ्गशब्दः तत्र आपदामिति षष्ठी बहुवचनं आपदां विरामः यः निष्कासि यत्र विरामः भवति कष्टमिति कष्टानां सर्वाणां कष्टानां सर्वेषां कष्टानां निवारणं विरामः निवृत्तिः भवति तादृशः रामः अस्ति तदनन्तरम् अभिरामः त्रिलोकानां त्रिलोके ये जनाः वसन्ति तेषाम् अभिरामः आनन्दं करोति आनन्दं जनयति इति अभिरामः सः श्रीमान् अपि अस्ति श्रीमान् अपि तस्य वर्णनमेव विशेषणं श्रीमान् प्रभुः सः नः प्रभुः रः श्रीमान् श्री श्रीः अस्य अस्ति इति श्रीमान् मतप्रत्यय एव गुणवान् बुद्धिमान् समानरूपं श्रीमान् मतप्रत्ययः युक्तः सद्धितान्तप्रत्ययः सद्धितान्तशब्दः श्रीमान् श्रीः अस्य अस्ति इति श्रीमान् अथवा श्री ददाति सर्वं जनं श्री ददाति श्रीमान् सः नः प्रभुः प्रभुः इत्युक्ते स्वामी सः ईदृशः रामः नः नः नाम किं नः अर्थः मम अस्माकं अस्माकं षष्ठी बहुवचनं मम मे आवयोः नौ अस्माकं नः अस्माकं प्रभुः रामः श्रीमान् अस्ति गुणविशेषणानि कानि अत्र रामस्य गुणविशेषणानि कल्पवृक्षाणाम् आरामः सकलापदां विरामः त्रिलोकानाम् अभिरामः आनन्दं जनयति श्रीमान् अपि अस्ति एतादृशः रामः अस्माकं प्रभुः अस्माकं रामः अस्माकं स्वामी इति अग्रे पठामः अग्रे पठामः तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ क्षीरकृष्णचिनाम्बरौ पदच्छेदनं
तरुणः रूपसम्पन्नः सुकुमारौ द्विवचने अस्ति तरुणौ तरुणः न तरुणौ तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकः विशालाक्षौ क्षीरकृष्णाजिनाम्बरौ तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ तदनन्तरं पुण्डरीकविशालाक्षौ इति एकं पदमेव समस्तपदं विशालाक्षौ पुण्डरीकविशालाक्षौ एकपदमेव तदनन्तरं क्षीरकृष्णाजनाम्बरौ पदमेकम् अर्थात् सुलभ एव इति मन्ये तरुणौ युवकौ सन्ति तरुणौ कौ रामलक्ष्मणौ रामः तथा लक्ष्मणः रामलक्ष्मणौ युवकौ रूपसम्पन्नौ रूपेण सम्पन्नौ सुन्दरौ इति सुन्दरौ तरुणौ युवकौ अपि स्तः सुकुमारौ सुकुमारौ इति सुकुमारौ तस्य अर्थः कः सदा तरुणः कुमारः तरुणः इत्युक्ते बालः अति काठिन्यं नास्ति इति कठिनत्वं कुत्रापि नास्ति काठिन्यं युवक इत्युक्ते वृद्धं नास्ति सुकुमारौ सम्यक्तया कुमारौ महाबलौ अतिबलशालिनौ पुण्डरीकविशालाक्षौ पुण्डरीक इति शब्दस्य अर्थं तु तस्य अर्थं दृष्टमेव पूर्वम् अस्माभिः पुण्डरीक पद्मनेत्रौ पद्मनेत्रौ समीचीनं पुण्डरीक इत्युक्ते कमलं सपद्मं किमर्थं पुण्डरीक इत्युच्यते कमलं सूर्यकुमारी भगिनी स्मर्यते वा नागेशमहोदय पुण्डरीक पुण्डति दर्पं दमयति पुण्डति पुण्डति पौडर् चूर्णं करोति चूर्णीकरोति दर्पं तस्य दर्पम् अन्येषां पुष्पाणां दर्पं चूर्णीकरोति इति पुण्डरीकं कमलम् अत्यश्रेष्ठपुष्पं कमलम् सर्वेषु पुष्पेषु श्रेष्ठपुष्पं कमलम् इति पुण्डरीकं पुण्डरीकं विशालाक्ष अक्षिणी विशालौ विशालौ स्तः इति विशालाक्षः द्विवचने विशालाक्षौ इति पुण्डरीकविशालाक्षौ पद्मनेत्रौ यस्य नेत्रौ पद्म पद्मपुष्पम् इव विशालौ सः सः पद्मनेत्रः अतः पुण्डरीकविशालाक्षः पुण्डरीकविशालाक्षौ समस्तपदं कीदृशसमस्तपदं कीदृशसमासः बहुव्रीहि एव बहुव्रीहि अत्र
विशालाक्षः इति अक्षपदं तु निर्दिशति, अक्षपदं रामलक्ष्मणौ निर्दिशति रक्ष तदर्थे बहुव्रीहिस्मात् पुण्डरीकविशालाक्षः तदनन्तरं क्षीरकृष्णाजनाम्बरौ क्षीरकृष्णाजिन एतौ यस्य अम्बरः अस्ति सः क्षीरकृष्णजनाम्बरः तौ अम्बरं वस्त्रं धारितवान् इति हरिणस्य हरिणमृगस्य अजिन इत्युक्ते चर्म कृष्ण कृष्ण इत्युक्ते कृष्णमृगः कृष्णमृग इति हरिण इत्यपि उच्यते तस्य अजिन इत्युक्ते चर्म त्वचा त्वक् कृष्णाजिनः यस्य अस्ति सः कृष्णाजिनः कृष्णाजिनं यः धारयति धरति अथवा धरति वस्त्ररूपेण सः कृष्णाजिनः अत्रापि बहुव्रीहिसमासेव क्षीर इत्युक्ते किं क्षीर वस्त्रं सामान्यवस्त्रं क्षीर सामान्यवस्त्रम् इति दुकूलाः इत्यादीनि सन्ति चेत् विशेषवस्त्राणि क्षीरम् इत्युक्ते सामान्यवस्त्रमेव क्षीरकृष्णाजिनाम्बरौ अम्बरौ अम्बर वस्त्रम् अम्बर हेवन् आल्सो रैट् अत्र अत्र वस्त्रं वस्त्रं अम्बरं नपुंसकलिङ्गशब्दात् परन्तु अत्र बहुव्रीहिः भूत्वा बहुव्रीहिसमस्तपदे क्षीरकृष्णाजनाम्बरः इति पुल्लिङ्गशब्दः रामम् अथवा लक्ष्मणं निर्दिशति परन्तु द्विवचने क्षीरकृष्णाजनाम्बरौ रामः तथा लक्ष्मणः द्वौ अपि क्षीरकृष्ण अजिनौ स्तः तादृशं वस्त्रं धृतवन्तौ तदनन्तरं अस्तु प्रश्नः अस्ति वा Chira and Ambaro, they are both meaning the same. They are used twice. Yeah. Chira is a vastra vishesha. Ambara, ambaram iti iti vastra mema. Achadana, ambaram ichukte achadanam kalu. Achadanam, vastram. Chira iti vastra vishesha. Vastra ste eka prakara. Vastra bheda. Samanya vastram. Samanya vastram. यथा उत्सवादिषु न धार्यते उत्सवादिषु दुकूलं पीताम्बर इत्यादीनि वस्त्राणि धारयन्ति परन्तु सामान्यतः सामान्य यथा सामान्य कुत्र अस्ति एतत् रामः रामलक्ष्मणौ कुत्र स्तः इदानीं वनवासे अरण्ये स्तः इत्युक्ते क्षीर वस्त्राणि धृतवन्तौ तदनन्तरम् अग्रे गिरिजा महोदय वदति वा अग्रे फलमूलाशिनौ दन्तौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रो दशरथस्तौ दशरथै दशरथस्तैतौ भ्रातरौ रामलक्ष्मणौ फलं मूलः अशिनौ आशिनौ अशिनौ दन्तः
दन्ताः तापसौ ब्रह्मचारिणौ पुत्रोः दशरथः तेतौ भ्रातरौ राम लक्ष्मणौः अन्य कापि साहाय्यं करोति वा सुनीता भगिनी फलमूलम् इत्युक्ते वृक्षस्य मूलम् आसीनो ये स्थितवन्तः दान्तौ शान्ते शान्तिरूपेण स्थितौ ते तापसौ तपः करोति ब्रह्मचारिणौ ब्रह्मचारिणं व्रतं कृतवन्तः करोति पुत्रौ दशरथस्य पुत्रौ चेत् स्थितौ तत्र स्थितौ भ्रातरौ रामलक्ष्मणौ तत्र वृक्षाग्रमूले स्थितः इति अर्थः फलमूलाशनौ इति एकं पदं फलमूल फलस्य फलानि तथा मूलानि तस्य मूलानि फलानि यस्य अशिनौ इत्युक्ते ग्रहणं खादति इति अर्थं खलु अशिनौ फलमूलं खादति ते फलानि खादति इति अशिनः फलमूलाशिनः फलं तथा मूलं खादति सः फलमूलाशिनः तौ फलमूलाशिनौ दान्तौ शमनम् इन्द्रियनिग्रहणं करोति सत्यम् इन्द्रियनिग्रहणम् अस्ति अस्य दान्तः शान्तः अथवा दमनं करोति इन्द्रियस्य दमनं करोति दान्तः दान्तौ तापसौ तपश्चर्यां करोति तापसः तपश्चर्या व्रते वृत्तिः व्रते अस्ति तापसः तौ तापसौ ब्रह्मचारिणौ ब्रह्मचारिन् शब्दः ब्रह्मचारिणौ ब्रह्मचारी व्रते अपि ब्रह्मचारिणौ ते तौ पुत्रौ दशरथस्य एतौ अस्य दशरथस्यैतौ सन्धिः अस्ति दशरथस्य योगः एतौ दशरथस्यैतौ वृद्धिसन्धिः दशरथस्यैतौ दशरथस्य प्लस् एतौ दशरथस्य पदस्य अन्वयः पुत्रौ शब्दस्य दशरथस्य पुत्रौ एतौ भ्रातरौ रामलक्ष्मणौ एतौ भ्रातरौ द्वौ भ्रातरौ रामलक्ष्मणौ दशरथस्य पुत्रौ सः तथा कीदृशौ स्तः फलमूलाशनौ फलं मूलं खादन्ति खादन्ति न द्विवचने खादतः फलं मूलं खादतः तदनन्तरं दान्तौ इन्द्रियस्य दमनं कुर्वतः तदनन्तरं तापसौ तपश्चर्यां तपश्चर्यावृत्तिं भवतः तदन् ब्रह्मचारिणौ ब्रह्मचारी व्रते अपि सः अग्रे अस्तु नागेश महोदय अशिनौ इस् समन् हु ईट् अश् धातु इति अस्ति अश्नाति अश्नाति अश् धातु भोजनमेव खादति इति अर्थः अश्नाति खादति इति अर्थः
अत्र अशिनौ इति कृदन्तपदं कृदन्तपदम् अस्ति. अशिनौ अशिनः यः खादति सः अशिनः. अग्रे पठतु महोदय. शरण्यौ शरण्यौ सर्वसत्त्वानां श्रेष्ठा सर्वधनुष्मतां रक्षकुल मेन्तारौ त्रायेतां नो रघुत्तमौ. शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मताम् अत्र अन्वयं पदच्छेदं तु सुलभः एव. पदच्छेदनं सुलभं. शरण्यौ सर्वसत्त्वानां सर्वसत्त्वानां शरण्यौ सर्वधनुष्मतां श्रेष्ठौ रक्षकुलनिहन्तारौ रघुत्तमौ. प्रायः रघु दीर्घ उकारः भवेत्. रघुत्तमौ रघुत्तमौ नः त्रायेताम् त्रायेताम् नः रघुत्तमौ. शरण्यौ सर्वसत्त्वानाम् इत्युक्ते सर्वसत्त्वानां सर्वजनानां सर्वभूतानां सर्वेषां भूतानां शरण्यौ. एते रामलक्ष्मणौ शरण्यौ. शरण्यम् इत्युक्ते शरणं स्वीकरणीयम्. आश्रयदातौ आश्रयदाता आश्रयदातारौ सर्वेषां भूतानाम् आश्रयदातारौ आश्रयौ सर्वधनुष्मतां ये सर्वधनुष्मतां श्रेष्ठौ सर्वधनुष्मतां सर्वेषां धनुष्मतां. ये जनाः सन्ति जगति भूमौ धनुर्धारेण श्रेष्ठः. धनुः धारयन्ति तस्मिन् सर्वेषु जनेषु श्रेष्ठः श्रेष्ठौ. धनुर्धारे धनुष्मतामिति धनुः धारयन्ति ते. धनुष्मतां षष्ठीभक्तिः बहुवचनं. श्रेष्ठौ. तदनन्तरं रक्षकुलनिहान्तारौ रक्षकुलनिहन्तारौ रक्षकुलस्य निवारणं कुर्वन्ति कुरुतः द्विवचने. रक्षकुल रक्षसां कुलस्य निवारणं अथवा मारणं कुरुतः. रक्षकुलनिहन्तारौ रघुत्तमौ. रघुत्तमित्युक्ते उत्तम रघुण रघुकुले उत्तमम् द्विवचनमिति मन्ये. सप्तमेन प्रथम प्रथमाय भवति रघुः उत्तमः. रघुकुले रघुकुले उत्तमौ रघुकुलजातौ तौ रामलक्ष्मणौ रघुकुले उत्तमौ. रघुकुले बहवः महाराजाः अभवन् तेषाम् उत्तमौ. नः अस्माकं त्रायेतां रक्षणं करोति. महोदय नः त्रायेतां मीनिङ्ग् रक्षणं करोतु. एकनिमिषम् द्रष्टव्यमस्ति. नः इत्युक्ते अस्माकम् इति अर्थः अपि अस्ति. अस्माकमेव त्रायेताम् इत्यस्य रूपम् अस्माकं रक्षयतु. इस् इट् त्रायेतः त्रायेत् इस् इट् विधिलिङ्ग्
विधिलिङ्ग् द्विवचनं भवेत् भवेतां भवेयुः तथा त्रायेतां त्रायेत् त्रायेतां त्रायेयुः त्रायेत् विधिलिङ्ग् भवेतां द्विवचने प्रथमपुरुषद्विवचने अस्माकं रक्षणं कुर्याताम् इति द्विवचने सर्वं सर्वाणि पदानि द्विवचने सन्ति अत्र प्रायः विरमामः विंशतितमश्लोकः तस्मिन् किञ्चित् काठिन्यमस्ति तत्र अग्रिमे सप्ताहे पश्यामः विंशतितमश्लोकम् नमस्कारः सर्वेभ्यः धन्यवादः महोदय धन्यवादः नमो नमः शुभदिनम् Thank you.